सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करल्लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। वचनादान गति विसर्ग आनंदजनकानि वाक्पाणिपादपायूपस्थाख्यानि पंचकर्मेन्द्रियाणि। अव्याकृत मूर्तामूर्तभेदेन दृश्यं त्रिविधं तत्र अव्याकृतम् अस्माभिर्विचारितं ततः परम् अमूर्तम् इदानीं विचार्यमाणं वर्तते। अमूर्तं नाम इन्द्रियैः ग्रहीतुम् अयोग्यं, यस्मिन् इन्द्रियविषयत्वं नास्ति, यत् इन्द्रियैः ग्रहीतुं योग्यं न भवति, तत् अमूर्तम् इत्युच्यते। नाम सूक्ष्मम् इत्यभिप्रायः। सूक्ष्मम् अमूर्तम् इत्युच्यते। तत्र आदौ पञ्चसूक्ष्मभूतानि, तेषां सूक्ष्माणि कार्याणि च, पञ्चभूतानां यानि सूक्ष्माणि कार्याणि सन्ति तान्यपि अमूर्तान्येव भवन्ति। तत्र ज्ञानेन्द्रियाणि अस्माभिर्विचारितानि। इदानीं पञ्चकर्मेन्द्रियाणि कानि, तेषां विषयाः के इत्येतदिदानीमुच्यते। वाक्पाणिपादपायूपस्थाख्यानि पञ्चकर्मेन्द्रियाणि। पञ्चकर्मेन्द्रियाणां नामानि एतानि सन्ति। वाक्, पाणि, पाद, पायु, उपस्थाः, उपस्थानि। एतेषां कार्याणि कीदृशानि इति चेत् वचनं, वागिन्द्रियस्य कर्म वचनम्। आदानम्, आदानं नाम ग्रहणं, पाणि इन्द्रियस्य कर्म ग्रहणम्। गतिः,
गमनं पादेन्द्रियस्य कर्म गमनं गतिः विसर्गः पायुविन्द्रियस्य कर्म विसर्गः आनन्दः उपस्थस्य विषयः आनन्दः उपस्थस्य कर्म आनन्दः तस्मात् एतानि इन्द्रियाणि क्रमेण एतेषां जनकानि भवन्ति वचनादीनां जनकानि वागादीनि इन्द्रियाणि भवन्ति एतच्च सर्वं मिलित्वा सप्तदशकं लिङ्गं ज्ञानशक्तिप्राधान्येन हिरण्यगर्भ इति क्रियाशक्तिप्राधान्येन सूत्रम् इति चोच्यते एतच्च सर्वं मिलित्वा एतत् सर्वम् इत्युक्ते पंच प्राणाः पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि मनः बुद्धिः एवं सप्तदश अवयवाः सूक्ष्मशरीरस्य सप्तदश अवयवाः इत्युच्यन्ते एते सप्तदश अवयवाः मिलित्वा एकं सूक्ष्मशरीरम् उत्पादयन्ति एतच्च सर्वं मिलित्वा सप्तदशकं नाम सप्तदश अवयवात्मकं यस्य एते सप्तदश अवयवाः सन्ति तादृशं लिङ्गं लिङ्गशरीरं सूक्ष्मशरीरम् उत्पादयन्ति इदं लिङ्गशरीरं ज्ञानशक्तिप्राधान्येन हिरण्यगर्भः इत्यभिधीयते वस्तुतः सूक्ष्मशरीरे ज्ञानशक्तिरप्यस्ति क्रियाशक्तिरपि वर्तते यदा तदेव सूक्ष्मशरीरं ज्ञानशक्तिप्राधान्येन व्यवह्रियते तदा हिरण्यगर्भः इति तस्य नाम तदेव यदा क्रियाशक्तिप्राधान्येन निर्दिश्यते तदा तस्य सूत्रम् इति नाम एवं नामद्वयं वर्तते तस्यैव लिङ्गशरीरस्य वस्तुतः इदं समष्ट्यभिप्रायेणोच्यते न तु व्यष्ट्यभिप्रायेण ज्ञानशक्तिप्राधान्येन हिरण्यगर्भः इति उच्यते क्रियाशक्तिप्राधान्येन तदेव लिङ्गं क्रियाशक्तिप्राधान्येन सूत्रम् इति उच्यते एतत्तु एतेषाम् आचार्याणां मतं वस्तुतः वेदान्तसारादिषु ग्रन्थेषु लिङ्गशरीरं हिरण्यगर्भः इति नोक्तो वर्तते तत्र किमस्ति समष्टि सूक्ष्मशरीर उपहितं चैतन्यं यदस्ति
तस्य हिरण्यगर्भः सूत्रात्मा इति नाम इति तत्रोक्तं वर्तते। तत्र उपाधिरेव हिरण्यगर्भः इति नास्ति। उपहितं यत् चैतन्यं वर्तते तत् चैतन्यं हिरण्यगर्भः। तस्यैव सूत्रात्मा इति नाम, अन्यन्नाम इति तत्रोक्तं वर्तते। प्रायः वेदान्ते तथैव व्यवह्रियते। हिरण्यगर्भः नाम न केवलम् उपाधिः किन्तु समष्टिसूक्ष्मशरीराभिमानी आत्मा चैतन्यम् एव हिरण्यगर्भः इत्युच्यते। यदि लिङ्गम् एव हिरण्यगर्भः इत्युच्यते तर्हि हिरण्यगर्भः जडः स्यात्। तत्तु अस्माकं न इष्टम्। तस्मादस्माभिः उपहितं चैतन्यमेव प्रायः हिरण्यगर्भः इति व्यवह्रियते। स एव सूत्रात्मा इत्यप्युच्यते। किन्तु अत्र आचार्याः ब्रुवन्ति लिङ्गम् एव हिरण्यगर्भः सूत्रम् इत्युच्यते इति। अत्र उपाधिदृष्ट्या एवम् उक्तं वर्तते, उपाधिप्राधान्येन। अयम् अमूर्तपदार्थः कार्यत्वात् व्यष्टौ समष्टौ च जीवोपाधिरेव। अयम् अमूर्तः पदार्थः, इदं लिङ्गशरीरम् अमूर्तं भवति। अमूर्तं किन्तु तदपि कार्यं न तु कारणं। कारणं तु अव्याकृतम्। इदं कारणं न भवति, कार्यम् एव भवति। नाम अविद्यायाः अव्याकृतात् उत्पन्नं कार्यमिदं लिङ्गशरीरम्। लिङ्गशरीरस्य कार्यत्वात् तदुपहितं यत् चैतन्यम् वर्तते तत् चैतन्यं जीवः भवति वा ईश्वरः भवति वा इति चेत् जीवः एव भवति। कुतः? कार्योपाधिरयं जीवः इति वाक्यं वर्तते। कार्योपाधिरयं जीवः कारणोपाधिरीश्वरः इति। तस्मात् व्यष्टिसूक्ष्मशरीरोपहितं चैतन्यं जीवः एव, तथैव समष्टिसूक्ष्मशरीरोपहितं चैतन्यम् अपि जीवः एव भवति, न तु ईश्वरः। एवं चेत् हिरण्यगर्भः अपि जीवः वा ईश्वरो वा? हिरण्यगर्भः अपि जीवः एव, विराड् अपि जीवः एव। समष्टिलिङ्गशरीरोपहितं चैतन्यं हिरण्यगर्भः। सः हिरण्यगर्भोऽपि जीवः एव, न तु ईश्वरः। केचन हिरण्यगर्भः एव ईश्वरः इति मन्यन्ते, किन्तु तन्न सम्यक्। यद्यपि उपासनायां हिरण्यगर्भे ईश्वरदृष्टिः क्वचित् क्रियते, तत्तु अस्माकं सम्मतमेव। किन्तु वस्तुतः हिरण्यगर्भः ईश्वरो न भवति। सः कश्चन उत्कृष्टोपाधिः जीवः।
वयमपि जीवाः, किन्तु अस्माकम् उपाधयः हिरण्यगर्भापेक्षया निकृष्टाः सन्ति। किन्तु हिरण्यगर्भः कश्चन उत्कृष्टोपाधिर्जीवो भवति इति कृत्वा तस्मिन् उपासनावसरे ईश्वरदृष्टिः क्रियते। किन्तु वस्तुतः सोऽपि जीवः एव। कार्यत्वात् कुतः सः जीवः? तस्य हिरण्यगर्भस्य उपाधेः कार्यत्वात् सोऽपि जीवः। कार्योपाधिरयं जीवः इति श्रुतेः। कार्यत्वात् व्यष्टौ समष्टौ च जीवोपाधिरेव। व्यष्टिरूपेण अपि इदं लिङ्गशरीरं जीवोपाधिर्भवति, समष्टिरूपेणापि इदं लिङ्गशरीरं जीवस्य एव उपाधिर्भवति, न तु ईश्वरस्य। ईश्वरस्य उपाधिः कः इति चेत् अव्याकृतम् ईश्वरोपाधिः। कारणोपाधिरीश्वरः इति श्रुतेः। तानि च तथा भूतानि भूतानि भोगायतनं शरीरं भोग्यं च विषयम् अन्तरेण भोगं जनयितुम् अशक्नुवन्ति जीवकर्म प्रयुक्तत्वात् स्थौल्याय पंचीकृतानि भवन्ति। एतावत्पर्यन्तं सूक्ष्मशरीराणां सृष्टिर्विचारिता। सूक्ष्मशरीराणि भोगसाधनानि भवन्ति, भोगस्य साधनानि भवन्ति। किन्तु केवलेन भोगसाधनेन जीवानां भोगो न सिद्ध्यति। जीवानां कर्मणां फलभोगार्थम् अन्यदपि किञ्चिदपेक्ष्यते। तत् किम् इति चेत् भोगस्य आयतनम् अपेक्षितम्। भोगस्य आयतनं किम्? स्थूलं शरीरम्। सूक्ष्मं शरीरं भोगसाधनम् इत्युच्यते, स्थूलं शरीरं भोगसाधनम् इत्युच्यते। स्थूलं शरीरं भोगायतनम् इत्युच्यते। भोगायतनम् इत्युक्ते यत्र एते भोगाः भुज्यन्ते, यदवच्छेदेन भोगाः अनुभूयन्ते, तदेव भोगायतनम् इत्युच्यते। वस्तुतः आत्मा तु सर्वत्रास्ति। आत्मा सर्वव्यापी। एवं चेदपि अस्माभिः सर्वत्र भोगो नानुभूयते। एकस्मिन्नेव प्रदेशे अस्माभिः भोगः अनुभूयते। कुत्र इति चेत् एतत् शरीरावच्छेदे। अस्मिन् शरीरे एव अस्माभिः भोगः अनुभूयते। इत्युक्ते इदं शरीरं भोगायतनम् इत्यर्थः। भोगस्य आयतनम्। यत्र भोगः अनुभूयते, यदवच्छेदेन भोगः अनुभूयते, तद् भोगायतनम्। भोगायतनम् अपेक्षितं वर्तते, नाम स्थूलशरीरमपेक्षितमस्ति। अपि च भोग्याः विषयाः, भोग्याः विषयाः अपि अपेक्षिताः सन्ति।
एतयोः सृष्टिः कथं भवति इत्येतदग्रे विचार्यते। तानि च तथा भूतानि भूतानि, तानि नाम अपञ्चीकृतानि भूतानि, तथा भूतानि तादृशानि इत्युक्ते सूक्ष्माणि इत्यभिप्रायः। भोगायतनं शरीरं भोग्यं च विषयम् अन्तरेण, एतद्वयम् अन्तरेण, एतद्वयं विना भोगं जनयितुम् अशक्नुवन्ति। एतानि सूक्ष्मभूतानि भोगं जनयितुं समर्थानि न भवन्ति। केवलेन भोगसाधनेन भोगो नोत्पद्यते। तस्मात् एतानि सूक्ष्माणि भूतानि पञ्चीकृतानि भवन्ति। भोगायतनस्य शरीरस्य भोग्यस्य विषयस्य च सृष्ट्यर्थम् एतेषां सूक्ष्मभूतानां पञ्चीकरणं क्रियते। तस्मादेतानि पञ्चीकृतानि भवन्ति। कुतः पञ्चीकृतानि भवन्ति? स्थौल्यप्राप्त्यर्थं, स्थूलत्वप्राप्त्यर्थं। यावत्पर्यन्तं तानि अपञ्चीकृतानि तिष्ठन्ति तावत्पर्यन्तं तानि सूक्ष्माणि। ते कथं स्थूलत्वं प्राप्नुयुः इति चेत् पञ्चीकरणद्वारा एतानि भूतानि स्थूलत्वं प्राप्नुवन्ति। तस्मात् स्थौल्याय पञ्चीकृतानि भवन्ति। अस्य पञ्चीकरणस्य प्रयोजकं किम् इति चेत् जीवकर्म प्रयुक्तत्वात्। जीवानां कर्माणि एव अस्य पञ्चीकरणस्य प्रयोजकानि भवन्ति। सृष्टौ येषां जीवानां भोगाः सम्पादनीयाः सन्ति तेषां यानि कर्माणि सन्ति तानि कर्माणि एव पञ्चीकरणस्य प्रयोजकानि भवन्ति। तस्मात् जीवकर्मप्रयुक्तत्वात् पञ्चीकृतानि भवन्ति। तत्र च प्रत्येकं पञ्चभूतानि द्विधा विभज्यन्ते। इदानीं पञ्चीकरणप्रक्रिया विव्रियते। तत्तु सर्वैः ज्ञातमेव। तत्र विशेषः कोऽपि नास्ति। पञ्चदश्यां वेदान्तसारे तत्त्वबोधे सर्वत्र अस्माभिः पठितमिदं। पञ्चदश्यामप्यस्ति द्विधा विधाय चैकैकं चतुर्धा प्रथमं पुनः स्वस्वेतरद्वितीयांश योजनात् पञ्च पञ्चते इति। इत्थं तदेव सैव पञ्चीकरणप्रक्रिया अत्र विव्रियते। तत्र नाम तेषु पञ्चभूतेषु प्रत्येकं पञ्चभूतानि एकैकं पञ्चभूतानि द्विधा विभज्यन्ते।
तत्र एकैको भागः, तत्र नाम द्विधा विभक्तयोः भागयोः, द्विधा विभक्तेषु भागेषु एकैको भागः नाम एकस्य भूतस्य एकः अर्धः, एकः अर्धभागः। एवं सर्वेषामपि भूतानाम् एकः अर्धः चतुर्धा विभज्यते। एकस्य अर्धस्य चतुर्धा विभजनं क्रियते। अपरः अर्धः तथैव स्थाप्यते, अपरम् अर्धं तथैव स्थाप्यते, अपरम् अर्धं चतुर्धा विभज्यते। तद्भागचतुष्टयञ्च स्वभागं विहाय इतरभूतचतुष्टयार्धभागेषु प्रविशति इति स्वस्य अर्धभागेन इतरेषाम् अष्टमभागेन च पंचीकरणात् मेलने अपि आधिक्यात् आकाशादिशब्दप्रयोगः। इदानीम् एकस्य अर्धस्य भागचतुष्टयं वर्तते, चत्वारः भागाः सन्ति। तेषु चतुर्षु भागेषु एकैकं स्वार्धभिन्ने अर्धे, स्वार्धभिन्नेषु अर्धभागेषु संयोजनं क्रियते। तदेव इदानीम् उक्तं। तद्भागचतुष्टयञ्च, यत् भागचतुष्टयं वर्तते स्वभागं विहाय नाम स्वस्य एव भूतस्य भागं विहाय, यदि आकाशस्य भागचतुष्टयं वर्तते तस्य आकाशस्य चतुर्षु भागेषु एकैकं भागम् आकाशेन अर्धभागेन सह न योज्यते। किन्तु आकाशभिन्नेषु अर्धेषु एकैकः भागः योज्यते। स्वभागं विहाय इतरभूतचतुष्टयार्धभागेषु, नाम आकाशस्य अर्धस्य चतुर्थं भागम् आकाशभिन्नेषु अर्धभागेषु योजनं क्रियते। प्रविशति, भागचतुष्टयं प्रविशति नाम संयोगं प्राप्नोति। आकाशं स्वीयम् अर्धं विहाय अन्येषु चतुर्षु अर्धेषु तस्य प्रवेशो भवति इति। एवं किं प्राप्तं? पंचीकृतं भूतं प्राप्तं। पंचीकृतं भूतम् इत्युक्ते तस्मिन् किं किम् अस्ति? पञ्चापि भूतानि सन्ति। पंचीकृते भूते पञ्चापि भूतानि सन्ति। नाम पंचीकृते आकाशे आकाशः अस्ति, वायुरस्ति, अग्निरस्ति, जलमस्ति, पृथिवी अप्यस्ति। प्रत्येकस्य भूतस्य किं परिमाणं? प्रत्येकस्य भूतस्य कः परिमाणः इति चेत् स्वस्य अर्धभागेन, स्वस्य अर्धभागो वर्तते। नाम
यदि आकाशः पञ्चीकृतः आकाशः इत्युच्यते तर्हि तत्र आकाशस्य अर्धभागो वर्तते। इतरेषाम् अष्टमभागेन च इतरेषां चतुर्णां भूतानाम् अष्टमभागः वर्तते। प्रत्येकम् अष्टमभागो वर्तते। एवं पञ्चानामपि भूतानां मेलनेन पञ्चीकरणं भवति। पञ्चीकरणात् मेलने अपि इदानीं कश्चन एवं प्रश्नं पृच्छेत्, पञ्चीकृते आकाशे पञ्चापि भूतानि सन्ति। यदि पञ्चीकृते आकाशे पञ्चापि भूतानि सन्ति तर्हि तस्य आकाशः इति नाम कथं प्राप्नोति? आकाशः इति तस्य अभिधानं कथं युज्यते इति कश्चन पृच्छेत्। तस्य उत्तरं बादरायणाचार्यैः अपि ब्रह्मसूत्रेषु उक्तं वर्तते। तत्र किञ्चित् सूत्रं वर्तते, वैशेष्यात्तु तद्वादस्तद्वादः इति। प्रायः द्वितीयस्य अध्यायस्य चतुर्थस्य पादस्य 22तमं सूत्रम् इति मन्ये। वैशेष्यात्तु तद्वादस्तद्वादः इत्यस्ति। भवद्भिः पठितं वा न वा इति न जाने। तदेव सूत्रमाश्रित्य इदानीमुच्यते, यद्यपि तत्र पञ्चापि भूतानि सन्ति तथापि आकाशस्य प्राधान्यं वर्तते। नाम अर्धभागः आकाशो वर्तते। 50% आकाशो वर्तते, आधिक्येन आकाशो वर्तते इति आकाशस्य प्राधान्येन तस्य आकाशः इति नाम भवति। मेलने अपि नाम पञ्चानामपि भूतानां संयोगे सत्यपि आधिक्यात् एकैकस्य भूतस्य आधिक्यात् हेतोः आकाशादिशब्दप्रयोगः। इदानीं केचन अन्ये किञ्चिदन्यद् वदन्ति। वस्तुतः पञ्चीकरणं श्रुतौ साक्षान्नोक्तम्। साक्षात् श्रुतिषु पञ्चीकरणं न अभिहितं वर्तते। तर्हि किमस्ति? तत्र छान्दोग्योपनिषदि 6 अध्याये त्रिवृत्करणम् उक्तं वर्तते। त्रिवृत्करणं साक्षात् श्रुतं वर्तते, न तु पञ्चीकरणम्। तथैव ब्रह्मसूत्रेष्वपि त्रिवृत्करणम् एव अनूदितं वर्तते श्रुत्यनुसारेण। तत्रापि पञ्चीकरणम् इति सूत्रं न दृश्यते। सूत्रकारैरपि पञ्चीकरणं मुखतः नोक्तम्।
इति कृत्वा केचन आचार्याः चिन्तयन्ति वस्तुतः पञ्चीकरणं नास्ति, पञ्चीकरणं वेदान्तसम्मतं नास्ति, त्रिवृत्करणम् एव वर्तते इति केषाञ्चिन्नयः, केषाञ्चिन्मतम्। तदिदानीम् आचार्यैः अनूद्य निराक्रियते। अत्र च त्रिवृतं त्रिवृतम् एकैकां करवाणी इति श्रुतेः त्रिवृत् कुर्वत उपदेशादिति सूत्राच्च त्रयाणामेव मेलनप्रतीतेश्च त्रिवृत्करणमेव केचिन्मन्यन्ते। अत्र च नाम अस्मिन् विषये, भूतानां विषये एवं श्रुतिर्वर्तते। त्रिवृतं त्रिवृतम् एकैकं करवाणी इति श्रुतेः। एवं छान्दोग्यश्रुतिः त्रिवृतं त्रिवृतम् एकैकं करवाणी। एकैकं नाम तेजः, आपः, अन्नम् इति त्रीणि भूतानि तत्र श्रुतानि सन्ति। तेषु त्रिषु भूतेषु तेजः प्रभृतिषु एकैकम् एकैकं भूतं त्रिवृतं त्रिवृतं करवाणी इति त्रिवृत्करणं श्रुतं वर्तते। इयमेव श्रुतिः सूत्रेण अपि अनूदितं वर्तते। त्रिवृत् कुर्वत उपदेशादिति सूत्राच्च त्रिवृत् कुर्वत उपदेशादिति सूत्रम्। तत्र संपूर्णं सूत्रम् एवं वर्तते। संज्ञामूर्तिक्लृप्तिस्तु संज्ञामूर्तिक्लृप्तिः त्रिवृत् कुर्वत उपदेशात् एवमस्ति सूत्रम्। संज्ञामूर्तिक्लृप्तिः त्रिवृत् कुर्वत उपदेशात्। तत् द्वितीयाध्यायस्य चतुर्थपादस्य 20तमं सूत्रं भवति। तत्रापि इति सूत्राच्च किं प्रतीयते इति चेत् त्रयाणामेव मेलनप्रतीतेः। त्रयाणाम् एव मेलनं, त्रयाणामेव भूतानां मेलनं श्रुतेः सूत्रादपि ज्ञायते। तस्मात् अपि च त्रयाणामपि मेलनप्रतीतेश्च श्रुतेः सूत्रात् प्रतीतेश्च। प्रतीतेश्च इत्युक्ते प्रत्यक्षेणापि प्रायः अस्माभिः त्रयाणामेव मेलनं दृश्यते, न तु पञ्चानां भूतानाम् इति। प्रत्यक्षेणापि प्रायस्तथैवानुभूयते। यथा पृथिवी जले मिलितं भवति, जलं पृथिव्यां मिलितं भवति, तेजः
तेजः पदार्थः अपि जले वा पृथिव्यां वा मिलितो भवति। तेजः पदार्थः कथं मिलितो भवति इति चेत् तत्र जले औष्ण्यं प्रतीयते। जले औष्ण्यं प्रतीयते नाम किं? जले तेजः पदार्थस्य मेलनं सञ्जातम् इत्यवगन्तुं शक्यते। एवं तेजसः जले वा पृथिव्यां वा मेलनं प्रायः भवति। अपि च नैयायिकरीत्या सुवर्णं तैजसपदार्थं भवति। नैयायिकरीत्या सुवर्णं तैजसम् इति ते मन्वते। सुवर्णं पृथिव्यां मिलितमेव उपलभ्यते। पृथिव्यामेव सुवर्णमप्युपलभ्यते इति कृत्वा तत्र सुवर्णस्य तैजसपदार्थस्य पृथिव्यां मेलनं प्रसिद्धं वर्तते। एवमपि त्रयाणामेव मेलनं प्रायः प्रत्यक्षेण प्रतीयते इति इदमपि त्रिवृत्करणे प्रमाणं भवति, न तु पञ्चीकरणे। इति त्रिवृत्करणम् एव केचिन्मन्यन्ते। वस्तुतः त्रिवृत्करणम् एव अस्ति। तदेव श्रुति सूत्रसम्मतम् इति केषाञ्चिन् मतम्। किन्तु इदं मतम् आचार्यैर्निराक्रियते। ते व्यदधिकरणन्यायेनैव निराकृताः। ते नाम त्रिवृत्करणं वदन्तः आचार्याः वियदधिकरणन्यायेन शारीरकमीमांसायां वियदधिकरणम् इति किञ्चिदधिकरणं वर्तते। न वियदश्रुतेः इतीदमधिकरणमारभ्यते। न वियदश्रुतेः द्वितीयाध्यायस्य तृतीयस्य पादस्य प्रथमम् अधिकरणम्। तत्र पूर्वपक्षः एवं वर्तते। आकाशस्य वियतः, वियतः नाम आकाशस्य सृष्टिर्नास्ति। आकाशस्य सृष्टिरेव नास्ति। कुतः? अश्रुतेः। अश्रुतेः इत्युक्ते छान्दोग्योपनिषदि आकाशस्य सृष्टिर्न श्रुता। तत्र तेजसः एव सृष्टिः श्रुता वर्तते। तेजसः, आपः, अपः, अपां न आपः अपां सृष्टिः, अपां सृष्टिः, अन्यस्य सृष्टिः। एतेषां त्रयाणामेव भूतानां सृष्टिः श्रुता वर्तते छान्दोग्ये। आकाशस्य सृष्टिर्न श्रुता इति कृत्वा आकाशस्य सृष्टिरेव नास्ति इति पूर्वपक्षः। तत्र सिद्धान्तः एवं न, आकाशस्यापि सृष्टिरस्ति। कुतः एवं वक्तुं शक्यते इति चेत् तैत्तिरीयके श्रुतं वर्तते। यद्यपि छान्दोग्ये आकाशस्य सृष्टिर्न श्रुता, तथापि तैत्तिरीयके तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः
आकाशाद्वायुः इति आकाशस्य वायोश्च सृष्टिः श्रुता वर्तते इति कृत्वा आकाशस्य सृष्टिरस्ति इति सिद्धान्तः। यदि आकाशस्य सृष्टिरस्ति तर्हि पञ्चीकरणावसरे नाम स्थूलसृष्ट्यवसरे पञ्चानामपि भूतानां मेलनम् अभवत् इति अवगन्तुं शक्यते। तदभिप्रेत्य आचार्यैरुच्यते वियदधिकरणन्यायेन एव तेषामाचार्याणां मतं निराकृतं भवति। ते वियदधिकरणन्यायेनैव निराकृताः। तथा हि कथं ते निराकृताः भवन्ति इत्येतद् विव्रियते। तथा हि तैत्तिरीयके तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः इत्यादिश्रुतेः छान्दोग्ये च त्रयाणां तेजोबन्नानां सृष्टिश्रवणेऽपि द्वयोरुपसंहारः। छान्दोग्ये त्रयाणां तेजोबन्नानां सृष्टिश्रवणे अपि द्वयोः नाम आकाशवायोः उपसंहारः करणीयः। नाम तयोः द्वयोरपि योजनं करणीयम्। यत्र त्रीणि एव भूतानि श्रुतानि सन्ति तत्र आकाशवायोः द्वयोरपि योजनं करणीयम्, उपसंहारः करणीयः। तत्कुतः इति चेत् अन्यत्र नाम तैत्तिरीयके पञ्चानां भूतानां सृष्टेः श्रवणं वर्तते इति हेतोः। नाम शास्त्रे यदि किञ्चित् एकत्र श्रुतं वर्तते अन्यत्रापि समाने प्रकरणे यत्र न श्रुतं किन्तु अन्यत्र श्रुतं तस्य उपसंहारः क्रियते। इदानीं पूर्वपक्षी एवं चोदयति यदि छान्दोग्ये त्रीणि भूतानि श्रुतानि सन्ति तेजः प्रथमतः तेजः ततः परम् आपः ततः परम् अन्नम् इति त्रयाणां भूतानां सृष्टिः एवं क्रमेण श्रुता वर्तते। प्रथमतः तेजः ततः परम् आपः ततः परम् अन्नम् इति क्रमः। अस्मिन् क्रमे तेजसः प्राथम्यम् अवगम्यते। किं प्रथमं सृष्टम् इति चेत् तेजः प्रथमं सृष्टम् इति छान्दोग्यस्य षष्ठाध्याये प्रतीयते। तत्र तेजसः प्राथम्यं प्रतीयते। इदानीं यदि आकाशस्य वायोः च सृष्टेः उपसंहारः क्रियते चेत् सः उपसंहारः कुत्र करणीयः? तेजसः सृष्टेः पूर्वं वा पश्चाद्वा? तेजसः सृष्टेः पूर्वमेव करणीयो भवति। कुतः? तैत्तिरीये तथा श्रुतं वर्तते खलु।
तैत्तिरीय के यः सृष्टेः क्रमः श्रुतो वर्तते सः एव क्रमः अत्रापि स्वीकार्यो भवति इति कृत्वा तेजसः सृष्टेः पूर्वम् आकाशस्य वायोश्च सृष्टिः योजनीयो भवति। एवं चेत् तत्र क्लेशो वर्तते। कः क्लेशः इति चेत् अत्र छान्दोग्ये तेजसः यत् प्राथम्यं प्रतीतं तत् प्राथम्यं त्यक्तं भवति। यदि तेजसः पूर्वम् आकाशः वायुः च योज्येते तदा किं भवति? तेजसः प्राथम्यं त्यक्तं भवति इति दोषः। प्राथम्यं त्यक्तं भवति इति चेत् यत् श्रुतं प्राथम्यं वर्तते तस्य त्यागः कृतो भवति इति श्रुतहान दोषः इत्युच्यते। अयं दोषः अस्ति इति पूर्वपक्षी वदति। तस्मादत्र आकाशस्य वायोश्च योजनं कर्तुं न शक्यते। योजनं क्रियते चेत् तेजः प्रथमं न तिष्ठेत्, तत्तु तृतीयं भवेत्। तस्य यत् प्रथमं स्थानं वर्तते तस्य त्यागः करणीयो भवति इति दोषः। तस्मादाकाशस्य वायोश्च योजनं कर्तुं न शक्यते इति पूर्वपक्षी ब्रूते। तदा सिद्धान्ती किं वदति इति चेत् यदि अत्र आकाशस्य वायोश्च समाहारः न क्रियते तर्हि अन्यः अस्माद्दोषादपि अधिकः कश्चन अन्यः दोषः भवति। सः कः इति चेत् यदि अत्र आकाशस्य वायोश्च समाहारः न क्रियते तर्हि किं वक्तव्यं भवति? आकाशस्य वायोश्च सृष्टिरेव नास्ति इति वक्तव्यं भवति। यदि आकाशस्य वायोश्च सृष्टिर्नास्ति इत्युच्यते तर्हि किमुक्तं भवति? यत् तैत्तिरीयके श्रुतं तस्य त्यागः कृतो भवति। तैत्तिरीयके आकाशस्य वायोश्च सृष्टिः श्रुता वर्तते। तस्य श्रुतस्य त्यागः कृतो भवति। एवं अन्यः दोषः सिद्धान्ति न उच्यते। अत्र किं भवति? यदि आकाशस्य वायोश्च उपसंहारः क्रियते तर्हि तेजसः प्राथम्यं त्यक्तं भवति। यदि उपसंहारः न क्रियते तर्हि आकाशस्य वायोश्च सृष्टेरेव त्यागः कृतो भवति इति उभयथापि दोषो वर्तते। पूर्वपक्षिणः मते अपि दोषः वर्तते। अस्माकं मतं स्वीक्रियते चेदपि तत्रापि कश्चन दोषो वर्तते। अस्माकं मतम् अपि पूर्णतया निर्दुष्टं नास्ति। तत्रापि प्राथम्यत्यागरूपः दोषः अस्ति एव। इदानीं किं करणीयम्? यत्र दोषः अधिको वर्तते सः पक्षः त्याज्यः। यत्र दोषस्य न्यूनता सः पक्षः आदरणीयः। अत्र कस्मिन् पक्षे दोषस्य आधिक्यं वर्तते इति चेत्
पूर्वपक्षिणः पक्षे दोषस्य आधिक्यं वर्तते। तत् कथम् इति चेत् पूर्वपक्षिणः मते आकाशस्य वायोश्च द्वयोः पदार्थयोरेव त्यागः करणीयो भवति। पूर्वपक्षिणः मते द्वयोः पदार्थयोः त्यागः करणीयो भवति। अस्माकं पक्षे किं पदार्थयोः त्यागः न कृतो भवति, किन्तु केवलस्य पदार्थधर्मभूतस्य क्रमस्य त्यागः कृतो भवति। नाम तेजसः प्राथम्यं, प्राथम्यम् इत्युक्ते कश्चन धर्मः, न तु पदार्थः। पदार्थस्य कश्चन धर्मः, सः धर्मः अस्माकं मते त्यक्तो भवति। तत्र पदार्थत्यागापेक्षया पदार्थधर्मत्यागः श्रेयान् इति अस्माकं मते दोषस्य न्यूनता वर्तते इति अस्माकं मतम् एव साधीयः। तस्मात् आकाशस्य वायोश्च सृष्टिः उपसंहरणीया इति निश्चीयते। तेजः प्राथम्य पदार्थ धर्मापेक्षया, तेजः प्राथम्यं, तेजसः प्राथम्यम् इति कश्चन पदार्थ धर्मः, न तो पदार्थः एव। तदपेक्षया आकाशवायु पदार्थयोः बलीयस्त्वात्, पदार्थ धर्मापेक्षया पदार्थः बलीयः, पदार्थः श्रेष्ठः, श्रेयान् इति कृत्वा पदार्थ त्यागापेक्षया पदार्थ धर्मत्यागः प्रशस्यतरो भवति। तस्मात् अस्माभिः तैजसः प्राथम्यं यत् प्रतीतं वर्तते तत् प्राथम्यम् अस्माभिस्त्यज्यते। तत् प्राथम्यं त्यक्त्वा आकाशस्य वायोश्च उपसंहारः क्रियते इति तत्र व्यदधिकरणे निश्चितं वर्तते। तत्र छान्दोग्ये आकाशस्य वायोश्च सृष्टिः अपि अभिप्रेता। यद्यपि छान्दोग्ये आकाशस्य वायोश्च सृष्टिर्न श्रुता वर्तते, तथापि आकाशस्य वायोश्च सृष्टिः छान्दोग्येऽपि अभिप्रेता इत्यवगन्तुं शक्यते। तत् कथम् इति चेत् तत्र अन्यः कश्चन हेतुरुच्यते। तत्र छान्दोग्यस्य षष्ठाध्याये उपक्रमे किं श्रुतं वर्तते? एकविज्ञानेन सर्वविज्ञानम्। यदि एकविज्ञानेन सर्वविज्ञानं प्रतिज्ञातं तर्हि तस्मात् एकस्मादेव सर्वस्यापि सृष्टिः इति छान्दोग्यश्रुतेः अभिप्रायः इत्यवगन्तुं शक्यते। यदि आकाशस्य वायोश्च सृष्टिः न अभिप्रेता तर्हि तस्य एकस्य कारणस्य विज्ञानात् सर्वविज्ञानं न संभवति। कुतः? आकाशः वायुश्च सतः कार्ये न स्तः इति कृत्वा तयोः विज्ञानं सतः विज्ञानान्न भवति। तस्मात्
यद्यपि आकाशस्य वायोश्च सृष्टिर्न श्रुता तथापि तदभिप्रेतम् इत्यवगन्तुं शक्यते इत्यभिप्रायः। छान्दोग्ये च एकविज्ञानेन प्रतिज्ञानात् एकविज्ञानेन सर्वविज्ञानं तत्र प्रतिज्ञातं वर्तते उपक्रमे उत तम् आदेशमप्राक्ष्यः येन अश्रुतं श्रुतं भवति अमतं मतम् अविज्ञातं विज्ञातम् इति एकविज्ञानेन सर्वविज्ञानं प्रतिज्ञातं वर्तते। तस्मात् आकाशवायोः अचेतनयोः आकाशवायु अचेतनौ पदार्थौ तस्मात् तयोः ब्रह्मणा सह ऐक्यं न संभवति। चेतनस्य श्वेतकेतोस्तु ब्रह्मणा सह तत्त्वमसीत्यैक्यं प्रतिपाद्यते, किन्तु अचेतनस्य ब्रह्मणा सह ऐक्यं न प्रतिपादयितुं शक्यते। तस्मात् ब्रह्मकार्यत्वं वक्तव्यं भवति। ब्रह्मकार्यत्वस्य आवश्यकत्वात् तस्मात् यदि ब्रह्मणः विज्ञानेन एव आकाशवायोः विज्ञानम् अपि भवति चेत् तस्य ब्रह्मकार्यत्वम् आवश्यकं भवति। अन्यथा तयोः ब्रह्मकार्यत्वम् अपि नास्ति, ब्रह्मणा सह ऐक्यम् अपि नास्ति इति कृत्वा एकविज्ञानेन तयोः विज्ञानं न संभवति। तस्मात् एकविज्ञानेन सर्वविज्ञान प्रतिज्ञानात् श्रुतेः अभिप्रायः एवम् इत्यवगन्तुं शक्यते। श्रुतेरभिप्रायः एवं नाम आकाशवायु अपि ब्रह्मणः कार्ये इति श्रुतेरभिप्रायः। यदि तन्मुखतः नोक्तं तथापि श्रुतेरभिप्रायस्तथा इत्यवगन्तुं शक्यते। इदानीं स्थापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।